ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अल्पाक्षरं संदिग्धं सारवत्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः उक्तानुक्तदुरुक्तानां चिन्ता ह्यत्र प्रवर्तते। उक्तानुक्तादुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञामनीषिणः तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्यया शिवसूत्राणि आदेशा आगमास्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः अथ तृतीयोऽध्यायः द्वितीयः पादः। अथ तृतीयोऽध्यायः द्वितीयः पादः एकाधिक एकशततमसूत्रम् अन्येष्वपि दृश्यते। अन्येष्वपि दृश्यते द्विवारम् अन्येष्वपि दृश्यते निष्ठा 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 सुयजोर् सुयजोर्मुखमणिप सुयजोर्ज्ञानिपे सुयजोर्ज्ञानिपे मणिप मणिप ङानिप सुयजोर्मणिप सुयजोर्मणिप सुयजोर्ज्ञनिप् सुयजोर्ज्ञनिप् जीर्यते रत्रन् जीर्यते रत्रन् जीर्यते रत्रन् छन्दसि लिट् छन्दसि लुट् छन्दसि लुट् लिडखानज्वा लितः कानज्वा लितः कानज्वा खवसुश्च क्वसुश्च क्वसुश्च भाषायां सदवसः श्रुवः भाषायं सदवसश्रुवः श्रुवः भाषायं सदवसश्रुवः
उपेयिवाननाश्वाननूचानश्च उपेयीवाननाश्वाननुचानश्च उपेयीवाननाश्वाननुचानश्च लुङ् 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 अनध्यतने लङ् नद्यतनीलं नद्यतनीलम् अभिज्ञावचने लृट् अभिज्ञावचने लृट् अभिज्ञावचने लृट् न यदि न यदि न यदि विभाषा साकाङ्क्षे विभाषा साकाङ्क्षे विभाषा साकाङ्क्षे परोक्षे लिट् परोक्षे लुट् परोक्षे लुट् अशश्वतोर्लङ् च हशश्वतोलं हश हशश्वतोर्लं च प्रश्ने हशश्वतो चासन्नकाले प्रश्ने चासन्नकाले प्रश्ने स प्रश्ने चासन्नकाले लट् स्मे लट्स्मे लट्स्मे अपरोक्षे च परोक्षे च परोक्षे च ननौ पृष्ठप्रतिवचने नौ पृष्ठप्रतिवचने नौ पृष्ठप्रतिवचने नन्वोर्विभाषा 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 पुरीलुङ् चास्मे पुरीलुं चास्मे पुरीलुं चास्मे वर्तमाने लट् वर्तमाने लट् वर्तमाने लट् लटशत्रशानचावप्रथमा समानाधिकरणे लटशत्रुशानचावप्रभा प्रथमा समानाधिकरणे लटशत्रुशानचावप्रथमा समानाधिकरणे सम्बोधने च संबोधने च संबोधने च सत्यापपाशरूपवीणातोलश्लोकसेनालोमत्वच वर्मवर्णचूर्णचुरादिभ्यो सत्यापपाशरूपवीणातुलिश्लोकसेनालोमत्वाच्च वार्मवार्णचूर्णचुरादिभ्यो णिच अचोण्निति अचोनिति अत उपधायाः अत उपधायाः निचश्च नीचश्च एतमति च युतमति च अर्ति ह्रीव्लीरीक्ष्णोयीक्ष्मायातां पुङ्नौ आर्ति ह्रीव्ली री नोयि क्षमायातां पुङ्नौ चुरादिभ्यः धातुभ्यः स्वार्थे निच् प्रत्ययः भवति। एतमति च सूत्रेण प्रेरणार्थे अपि निच् भवति। अन्येभ्यः धातुभ्यः अपि इत्युक्ते अन्येभ्यः गणेभ्यः धातुभ्यः अपि एतमति च सूत्रेण निच् प्रत्ययः भवति। निजन्तः निजन्ताः धातवः सनाद्यन्तः धातवः इति सूत्रेण सार्वधातुके प्रत्यये परे शब् भवति इति दृष्टवन्तः। चुरादयः धातवः द्विधा भवति, नित्यनिजन्ताः वा निजन्ताः। येभ्यः धातुभ्यः निच् प्रत्ययः नित्यं भवति ते नित्यनिजन्ताः। येभ्यः विकल्पेन भवति ते धातवः वा निजन्ताः। अतः नित्यनिजन्ताः वा निजन्ताः ते के इति विस्तारेण वयं पश्यन्तः वयं पश्यन्तः स्मः। तत्र आकुस्मीयाः आत्मनेपदिनः तद्वत् आगर्वीयाः अपि आत्मनेपदिनः भवन्ति। ये धातवः सन्ति
आकुस्मी येभ्यः आगर्भेभ्यः भिन्नाः धातवः ये धातवः ते उभयपदिनः निचश्च सूत्रेण उभयपदिनः तत्र नित्यनिजन्ताः नित्यनिजन्ताः चुरादयः इति प्रथमविभागः तत्र आकुस्मी याः नित्यनिजन्ताः तत्र आकुस्मीयान्तर्गणे वा निजन्ताः अपि वैकल्पिकनिजन्ताः अपि सन्ति अतः नित्यनिजन्ताः चुरादयः नित्यनिजन्ताः आकुस्मीयाः तदनन्तरं वा निजन्ताः आकुस्मीयाः तत्र एते धातवः सन्ति इति दृष्टवन्तः आस्वदीयाः इति धातवः तत्र आस्वदीयान्तर्गणे ये धातवः यत्र धातवः सकर्मकः भवति तत्र निच् भवति यत्र अकर्मकः तत्र निच् न भवति अतः एते धातवः वा निजन्ताः आदृश्याः तु नित्य वा निजन्ताः एव तत्र गणसूत्रमस्ति आदृश्याः वा इति अतः आदृश्यान्तर्गणे ये धातवः सन्ति ते वैकल्पिकनिजन्ताः ये यस्मिन् अथवा ये धातवः इदितः उदितः इत्यादयः वर्तन्ते ते अपि वा निजन्ताः एव अत्र इत्संज्ञकस्य फल अभावात् एतत् ज्ञापकं भवति यत् एते वैकल्पिकनिजन्ताः इति तत्र वा निजन्ताः तत्र नित्वकरणमपि नित्वकरणेन ज्ञापकं भवति धातुः वैकल्पिकनिजन्तः तद्वत् ऋकारान्त ह्रस्वऋकारान्तस्य धातोः अपि एतदपि दृष्टं दीर्घकरणत्वेन ज्ञापितं भवति धातुः वैकल्पिकनिजन्तः इति तद्वत् अत्रापि गुषिर् एते अपि वा निजन्ताः तदनन्तरम् अस्ति अदन्ताः तद्विषये विस्तारेण पश्यामः अदन्तचुरादिगणे अदन्ताः वर्तन्ते तत्र वा निजन्ताः तत्रापि आगर्वीयाः तत्रैव आगर्वीयाः सन्ति आगर्वीयाः आत्मनेपदिनः तत्र आगर्व्यान्तर्गणे वैकल्पिकनिजन्तः अपि अस्ति अदन्त अन्तर्गणे नित्यनिजन्ताः अपि सन्ति नित्यनिजन्ताः अदन्ताः आगर्वीयाः ये धातवः शेषाः भवन्ति अदन्तगणे ते नित्यनिजन्तः इति विभागः कृतः तत्र नित्यनिजन्ताः चुरादयः येभ्यः धातुभ्यः निष्प्रत्ययः भवति ते अत्र उक्तम् अजन्तधातवः अतुपद अलन्तधातवः अतुपदा इत्तुपदा उत्तुपदा इति धातवः तत्र ञपादयः अपि दृष्टवन्तः ञपादयः मिताम्रस्व इति सूत्रेण अतोपदयः इति सूत्रेण वृद्धिं कृत्वा अनन्तरं ह्रस्वः भवति ञपादयः ञपादि इति अन्तर्गणः वर्तते तत्र ञप् आरभ्य केचित् धातवः सन्ति तत्र अत्र उक्ताः सन्ति एते नित्यनिजन्ताः एव अतोपदायाः इति सूत्रेण वृद्धिं कृत्वा पुनः मिताम्रस्वः सूत्रेण ह्रस्वकरणम् अनन्तरं मितुपदः धातवः सन्ति तत्र इदानीं केचित् धातवः सन्ति तेषां रूपाणि पश्यामः नित्य नित्यनिजन्ताः चुरादयः सन्ति तत्र इत्युपदा धातवः चुरादिगणे इत्युपदा धातवः इदानीं पश्यतु विल अस्ति क्षेपे अर्थे प्रयुज्यते
तस्य किं रूपं वदतु वाचस्पति। विलय हम्म? विलय विलय कथं सर। वि- विल प्लस वेलय नित्य निजंता विल प्लस विच वि वे वेलय वेलयति विलयति वेलयते। अत्र अंशद्वयं ज्ञातव्यम्। प्रथम अंशः निच् भवति, द्वितीयः धातुः उभयपदी भवति। तद्वत् श्लिष् श्लेषणे क्लेशय श्लेषय निच् भवति एव, धातुः श्लेषयति श्लेषय श्लेषयते। पिस् पेशय पेषय पेषयति पेषयते। पेशय स्निग् धातु स्नेह चतुर्थगणे अपि अस्ति, किन्तु एषः धातुः चुरादिगणे वर्तते। स्नेहय स्नेहय स्नेहयति स्नेह स्नेहयते। एते एव इत् उपदा धातुः। इदानीम् उत् उपदा धातुः तत्तु दृष्टवन्तः। ऋत् उपदा धातवः तदपि दृष्टवन्तः। शेष धातवः एव बहवः धातवः सन्ति। केचित् धातुं कांश्चित् धातून् पश्यामः अद्य। पिच्छ धातुः दृष्टवन्तः। इदानीं म्लेच्छ इति धातुः अव्यक्तायां म्लेच्छ म्लेच्छ इति धातुः अव्यक्तायां वाचि इति अर्थे। वदतु किं रूपं। नित्य निजन्तः म्ले म्लेच्छय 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 धातुः उभयपदी भवति, अतः म्लेच्छय म्लेच्छयते म्लेच्छयति अथवा म्लेच्छयते। तद्वत् अर्ज धातु अर्जय प्रति यत्ने अर्थान्तरे अपि वर्तते। द्रव्यम् अर्जयति इति अर्थान्तरे अपि वर्तते। अर्जय अर्जयति अर्जयते। अर्जयति तद्वत् बहवः धातवः सन्ति, शेष धातवः। इदानीम् ऊर्ज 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 धातुः बल प्राणनयोः। ऊर्जय ऊर्जय ऊर्जयति ऊर्जयते। ऊर्जय पूजा पूजायां पूजय पूजय पूजयति पूजय पूजयति पूजयते। तद्वत् मार्ज मार्जयति मार्जयति कीट कैटय कथं कीटय कीटय उपदा रस्व नास्ति। उपदा रस्वः कीटय नास्ति। कीटय कीटयति कीटयति कीटयते। तद्वत् अट्ट
नादरे अटय अटय अट्टय अट्टयति अट्टयते कुट्ट कुट्ट छेदन दर्शनयोः रूपम कुट्टय कुट्टय कुट्टयति कुट्टयति कुट्टयते तद्वत् कट्ट कट्टय संवरणे कट्टय कट्टयति कट्टयते इति बहवः धातवः सन्ति भवन्तु नित्यनिजन्ताः आकुस्मीयः ये धातवः नित्य आकुस्म्यान्तर्गणे नित्यनिजन्ताः तत्र वैकल्पिकनिजन्ताः अपि सन्ति इदानीं नित्यनिजन्ताः के इति पश्यामः उदाहरणार्थं बल लल लल् ईप्सायाम् वदतु किं रूपं लालय लालय अनन्तरं लालयते लालयते ललयति भवति वा न ललयते आकुस्मीयाः आकस्मिकायाः आत्मनेपदी आत्मनेपदी यस् स्पश् न तु स्पर्श स्पर्श स्पश् स्पश इति धातुः ग्रहण संश्लेषण योः अर्थे प्रयुज्यते वदतु पाशय स्पाशय स्पाशय स्पाशयते चित चित संचेतने वदतु चेतय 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 चेतयते चेतयते विद विद धातुः चेतनाख्या आख्यान निवासेषु अर्थे प्रयुज्यते वेदय वेदय वेदयते तद्वत् डिप संघाते धातु अस्ति डिप् धातु डेपय डेपय डेपयते डेपयते अनन्तरं त्रुट त्रुट दिवादिगणे अपि अस्ति त्रुट् धातुः अत्रापि अस्ति छेदने त्रोटय त्रोटय त्रोटयते इति अस्मिन् गणे अपि बहवः धातवः सन्ति पश्यामः वानिजन्ताः आकुस्म्यः तत्र दृष्टवन्तः एते धातवः एव वैकल्पिक निजन्ताः आकुस्म्यान्तर्गणे
वैकल्पिक निजन्ताः। तदनन्तरम् आस्वदीयः, यत्र धातुः अकर्मकः भवति तत्र निच् भवति, अकर्मकः यत्र अकर्मकः तत्र निच् न भवति, अतः रूपद्वयं किल। तत्र आस्वदीयान्तर्गणे अत्र बहवः धातवः सन्ति, तेषां रूपमपि पश्यामः इदानीं। पश्यतु, गतवर्गे श्वद् नद श्वद् धातुपर्यन्तं दृष्टवन्तः। इदानीं दल धातुः अस्ति, दल धातुः दल विदारणे वदतु किं रूपं, रूपद्वयमस्ति। दालय हम्म? दालय दालय, अन्यरूपं दल दल। यत्र निच् भवति तत्र दालय इति रूपं, यत्र निच् न भवति शप् कृत्वा दल, दालय। वदतु परस्मैपदी वा आत्मनेपदी? उभयपदी उभयपदी। दल दालयति दालयते दलति दल परस्मैपदी एव किल। तद्वत् नल नल भाषार्थः। वदतु। नालय नल नालयति नालयते नलति। तद्वत् ग्रस ग्रस् धातु ग्रहणे। वदतु। ग्रासय ग्रास ग्रासयति ग्रासयते ग्रसति। ग्रसत्। रुजा रुज् धातु हिंसायां। रोजय रो रोज no रोज रोज yes रोज रोजयति रोजयते रोजति। पुट धातु अस्ति, पुट् भाषार्थः। पोटय हम्म? पोटय पोट पोट पोटयति पोटयते पोटति। पुटति। तद्वतेव रुट लुट, रुट् लुट्, सर्वे भाषार्थः एव। रूपं रोटय रोटय रोट लोट, लोटय रोटयति लोट लोट। तेन रूपं भवति रोटयति वा अथवा रोटयते रोटति, लोटयति लोटयते अथवा लोटति। तत्र बहवः धातवः सन्ति भाषार्थाः, सर्वे भाषार्थाः। भवतु। अनन्तरम् अनन्तरं किम् अस्ति? 4 and 5 आदर्शीयाः अथवा युजादयः इति अन्यनाम अस्ति। आदर्शीयाः वा इति अस्ति, अतः निष्प्रत्ययः विकल्पेन भवति। तत्र मया उक्तं गतवर्गे त्रीन् धातोः किं कथम् एतद् रूपं भवति इति, किन्तु न दृष्टवान्, क्षम्यताम्। आगामि कक्षायां वदामि कथं प्रीणयति भवति इति। भवतु। प्रीङ् धातुः अस्ति,
हम्म, तत्र तर्पणे इदानीं ली धातुः द्रवीकरणे वदतु किं रूपम्? वचस्पति। Uh, this E will be Vridhi. वृद्धि, यस। Yes. So इगन्तस्य वृद्धिः। Vridhi. So तेन हम्म, Lay plus Nich. हम्म, Lai लाई, लाई plus yes plus प्लस ई, अनन्तरं plus लाई shop प्लस शप्, plus shop लाये, la लायै, laye laye देन् laye लायय, laye yes लायय, शप् कृत्वा लय, laye गुणाङ्गकार्यमेव। लाययति अथवा लाययते, लयति किल? um, तद्वत् दूञ् धातुः, दू कंपने, Dhavaya हम्म, तत्र दू प्लस निच्, plus Nich Dhav Dhavi Davya da Dhav Davya धावय, Dhavaya धव, धावयति धावयते अथवा Dhavati धावयति। अत्र पश्यतु सूत्रपाठं सप्तम अध्याये तृतीयपादे निष्प्रत्यये परे किं भवति इति उक्तम्। आ, तत्र आम्, केनचित् सूत्रेण नुक् आगमः अपि भवति दूञ् धातोः। नुक् आगमं कृत्वा दून् इति रूपं भवति, तेन दून् इति रूपं केन कथं भवति इति चिन्तनीयम्। नुक् आगमः भवति, कथं नुक् भवति अथवा वार्तिकमस्ति वा इति द्रष्टव्यम्। एकनिमिषं पश्यामि, किञ्चित् वार्तिकमस्ति वा इति द्रष्टव्यम्। सप्तम अध्याये प्रीधातुः अपि एतावदेव। वाग्रा प्रत्यये परे तत्र नुक् कथां लीलोर्नुक् लुक् अन्यवस्थायां स्नेहविपातने फातेर्नौ वक्तव्यः, लुक् वक्तव्यः, तत्र लुक् भवति। जनिवद्योश्च कथं लुक् भवति?
चिन्तय। भवतु इति तत्र सूत्रमस्ति। एकं सूत्रमस्ति, तेन अन्यरूपमपि अस्ति। दूनय नुक्काहं कृत्वा केन सूत्रेण इति वदामि आगामिकक्षायां। प्री धातोः अपि तत्रापि एतदपि वदामि। दून् इति नुक् अगं कृत्वा दून् इति रूपं, दून् प्लस् निच्, तेन दूनी इति रूपं, दूनी प्लस् शप् दूने दून दूनय, दूनय इति रूपम्। अतः रूपत्रयम् अस्ति। दूनय, दूनयति, दूनयते। वदामि आगामिकक्षायां कथं नुक् आगमः केन सूत्रेण भवति इति दृष्ट्वा वदामि। ओके, I'll tell this next class. But I have to check the sutram. Which sutram, by what it becomes? Nijanta. Okay. Or I can tell now itself, but I want to make sure that it is covered here. Just a minute. Nijanta rupam. Which I will try now itself. Dhatu, dhru dhatu. Dada, didi, dhru. और the अंतर्गत दूंश कंपनी सकर्मक धातुः। क्षम्यतां, दृष्ट्वा वदामि आगामिकक्षायाम्। ओके, भवतु। देन् नेक्स्ट कैटेगरी, वा इदितः उदितः। तत्र चजि अन्तिमधातुः चजि। इदानीं तुजि धातुः, तुज् धातु कस्मिन् अर्थे प्रयुज्यते? हिंसा बलादान निकेतनेषु। वदतु। वैकल्पिकनिजन्तः अत्र इदित्करणं। किमर्थं? फल अभावात् इदित्करणेन ज्ञापकं भवति, निच् प्रत्ययः विकल्पेन भवति। वैकल्पिकनिजन्तः एते। वदतु रूपद्वयं। तुञ्जय, तुञ्ज्, तुञ्जय अथवा तुञ्ज, तुञ्ज। तेन रूपं तुञ्जयति तुञ्जय, अथवा तुञ्जयते, तुञ्जति, तुञ्जति, तुञ्जति। तद्वत् पिजि धातुः, पिच् धातुः कस्मिन् अर्थे? एतदपि हिंसा बलादान निकेतनेषु अर्थे एव प्रयुज्यते। रूपं पिञ्जय, पिञ्जय, पिञ्ज, पिञ्ज, पिञ्जयति, पिञ्जयति, पिञ्जयते, पिञ्जयते, पिञ्जति, पिञ्जति। चुटि, चुट् धातु छेदने, टु कट। वदतु रूपं। चुण्टय, चुण्टय नुं कृत्वा अनन्तरं पदान्तनकारस्य अनुस्वारादेश अनुस्वारस्य परस्वर्णः, तेन चुण्ट्, चुण्टि, चुण्टे, चुण्टय किल? चुण्टय, चुण्ट, चुण्ट, चुण्टयति अथवा चुण्टयते, चुण्टयति, चुण्टति, चुण्टति। अत्रापि बहवः धातवः सन्ति। वटि, वट्, विभाजने किं रूपं?
वंटय वंटय अथवा वंट वंट वंटयति वंटति वंटयते वंटयति वंटति वंटति इति अत्रापि बहवः धातवः सन्ति। वानिजन्तः दृष्टवन्तः। इदानीं वानिजन्ताः अदन्ताः तत्र निजन्ताः वानिजन्ताः अदन्ताः तत् वानिजन्ताः तत्र धातुपाठं पश्यतु। अदन्ताः इति 240 onwards सर्वे अदन्ताः एव। अत्र अदन्ताः अदन्ताः तत्र एव अस्ति आगर्वीयाः आगर्वीयाः अपि। आगर्वीयाः आत्मनेपदिनः। आगर्वीयाः सर्वे अदन्ताः एव। अतः अत्र वा निजन्ताः अदन्ताः सन्ति। वा निजन्तः अदन्तः आगर्वीयः सन्ति अस्ति। नित्यनिजन्ताः आगर्वीयाः अदन्ताः सन्ति। अन्ते शेष धातवः सन्ति इति चतुर्णाम् इति विभागः चतुर्विधाः भवन्ति। विभागः अदन्त गणधातूनां विभागः चतुर्धा भवति। नित्य वा निजन्ताः अदन्त गणे एव आगर्वीयाः अपि सन्ति। तत्र नित्य आगर्वीयाः नित्य निजन्ताः आगर्वीयाः वा निजन्ताः आगर्वीयाः तदनन्तरं शेष अदन्ताः सन्ति भवन्तु। शेष अदन्ताः इत्युक्ते के? नित्य निजन्ताः अदन्ताः पश्यतु। तदेव अत्र मया उक्तम्। अदन्ताः वा निजन्ताः अदन्ताः अदन्तानां मध्ये आगर्वीयाः। तत्र एतद् भवतु। वा निजन्तः अदन्तः आगर्व्यः इति तत्र एकः एव धातुः सन्ति। अतः अदन्तः इति गर्भ धातुः एव वैकल्पिक निजन्त आगर्वीय अदन्त धातुः एकः एव। वा निजन्तः अदन्ताः वा निजन्तः अदन्तः आगर्वीयः नित्यनिजन्ताः सन्ति। अनन्तरं शेष धातवः इति विभागः चत्वारः विभागाः सन्ति। 4 classifications, 4 divisions we can make. One is nitya nijantaha. This is not a special case. Adantana madhye agarviyaha kutra asti adantana madhye. Then tatra excuse yes. me. अगर्भ्याः only अष्ट धातवः सन्ति। Yes, they are the subset. They are inside adantaha. Okay. Agarviyaha atmanepadiнаः, they are inside adantaha. Among the agarviyaha, one dhatu only va nijantaha. Balance all agarviyaha are nitya nijantaha. Okay, agarviyaha divided into 2 types. One is va nijantaha, other one is nitya nijantaha. Agarviyaha. And agarviya is inside adantaha.
Okay. All Agarviya dhatus are adantaha only. Okay. And Agarviyaha atmanepadinaha. Okay. Then Teshu Garva iti dhatuhu asti. Dhatoho Garv dhatoho निच प्रत्यय विकल्पेन भवति अतः वा निजन्तः अदन्तः आगर्वीयाः नित्य निजन्तः अदन्तः आगर्वीयाः इति विभागद्वयम् अंडरस्टैंड टू टाइप्स among the agarviya and one we saw va nijantah adantah other one is shesha nitya jata adantah should be nitya nijantah adantah understand so four types is it clear Yes. already six types we have 10 types we have seen okay 10 is the ninth one is not really a type it's okay assuming that okay So so four types of eight adanta. types you have seen four types you are going to see now yeah sorry Four types of adanta. yes four types we can take four types to be 8 10 11 and 12 9 is not a particularly a type just mentioning agarviyaha is located inside adanta that's it it's not a type as Okay. such Yes. therefore four types are there one is va nijantaha adantaha and nitya nijantaha adantaha which is sheshaha and agarviyaha we can divide into two types va nijantaha agarviyaha why nijantaha singular adantaha because only one dot garv dhatu alone and rest of the dhatus of the agarviyaha that is as you said eight dhatus so 8 minus 1 seven dhatus nitya nijantaha adantaha agarviyaha clear that is what we are going to see okay so four Yes. types now let us see this 10th conjugation these classifications are important and it is little confusing also so I had to but I have done one more type as it's not really type which is okay as it is this and I felt like it is adding it as one. Okay, now let us see. Va nijantaha. Now see dhatu pata. Dhatu patam pashyatu. Va nijantaha. How do we know va nijantaha? Okay. Now these dhatus. Dhatus which do not have rasva akara as a penultimate. Please listen. Rasva akara as penultimate, which do not have lagu equal letter also, which do not have rasva akara, which do not have rasva, mean ragu ik upada, and also guru letter as upada not there. And those dhatus which are not shopadesha dhatus, and also those dhatus which are not nama dhatus. With those dhatus, nich pratyaya will come optionally. Now it will be confusing what I said. I will type and show the dhatus. Please see. Va nijantaha. How do you say? How do you know which is optional? I'll type in English. Yesham dhatunam. What I said in English. I will type in, tell in Sanskritam and then type in Sanskritam. Yesham dhatunam upada varnaha. Rasva akaraha va lagu ik varnaha va
गुरु स्वरः, स्वरा मीन्स वर्बल, वा नास्ति, येषां ये धातवः शोप, that is shakara as the first letter of the dhatu, shopadeshah, shopadeshah न सन्ति, ये धातवः नामधातवः न सन्ति, तेभ्यः धातुभ्यः निच् विकल्पेन भवन्ति, भवति. Try to understand. Yes. येषां धातूनाम् उपधावर्णः ह्रस्वकारः वा लघु इक् वर्णः वा पुरुस्वरः वा नास्ति, should not be. That is number one. ये धातवः शोपदेशः न सन्ति, number two. ये धातवः नामधातवः न सन्ति, तेभ्यः निच् विकल्पेन भवति. Now we have to find from these adantaha what those dhatus are, and those dhatus we have to put it in the table. That is what we are doing it. I'm doing it. For all the ganas, for all the subdivisions which what we have seen before, for eight subdivisions. That's what I was doing. Similarly, here also we are going to do. Understand? Yes. We cannot go by this because some are nityanijanta. So we have to see this condition. Kata, if you take kata dhatu, kata vakya prabandhe. It has Haswa Akara. Haswa. So Haswa. this dhatus, katha dhatu, just a minute. Katha dhatu, I'll give some, cannot directly take katha because it is because nitya nijanta it is katha, kathayati only, there is no katati, cannot take that. I'll give some other example. Adanta dhatu ki upada. Just a minute. You can take the dhatu. Like as it's given here. Okay. We'll see that and then the dhatu pata a little later. I will type here and then show you. There's a dhatu, valk dhatu. See, some dhatus may be there in this dhatu pata or some may be in Kshir Tarangini. So I'm taking like this. Dhatu is valk. Dhatu artha is darshane. See this dhatu, pashatu, valk, iti adanta dhatu, valka. Adanta dhatu, upada, natu Lakar. rasvakaraha, natu lagu ikvarnaha, guru swaraha api nasti. शोपदेशः अपि नास्ति, नामधातु नास्ति, अतः यस्मादातोः निच् विकल्पेन भवति, तेन निच् कृत्वा वल्की वल्के वल्कय इति एकं रूपम्, अन्यरूपं वल्क.
I'm sorry. To know if it is Namadhata, Dhatavaha, it's only by Don't the worry. meaning. Namadhatu, some we are that we'll find out. At this, some that we'll find out. So Valk Dhatu. So Upada letter is Valkha. Adanta Dhatu. Upada is not a Rasvakara. Upada is not Lagu. Guru Swaraha pi Nasti. Guru letter should be a Dirga. That also not there. Guru Dirgam Cha or Upada letter. Shopadesha, that also not there. Namadhatu, not there. Therefore. Now, similarly, other Dhatu, you will understand slowly. We see. Dhatu, Vishka, Tadapi, Darshane. Now, here the Rupam is Darshaya. No. Vishkaya. Vishkaya. Vishka. Vishka. So, Vishkayati, Vishkayate, Vishkaya. Ubepadi, and Vishkati. Okay. Now, see this Dhatu. Danda Dhatu. Danda. Danda, all are Adanta, Adantaha eva. Danda, Nipatane. Rupam Kim. What is Upada letter? Upada. Dakar. Upadavarnaha, Dakara. न तो रस्वाकार न तो लघु इक न तो गुरु स्वर न तो शोपदेश धातुः अतः निष्प्रत्ययः विकल्पेन भवति तेन दण्ड दण्डी दण्डे दण्डय अत्र दण्ड इति दण्डयति दण्डयते अथवा दण्डति इति अत्र वानिजन्ताः दन्तः बहवः धातवः सन्ति. We will do all one by one. These dhatus. Let us see. Adantana madhye agarviyaha. The dhatus are aglopinaha. Akara becomes lopaha when adadhatuka pratyaya follows. I told, remember? Ato lopaha by that. Remember that? Akara Yes. of the anga will become lopaha, ato lopaha dhatuke by that sutra. When adadhatuka pratyaya follows the anga ending with akara, the akara becomes lopaha. Here dhatu is adantaha. Therefore, when you add nich being adadhatuka pratyaya, akara becoming lopaha, they are aglopinaha dhatavaha. Just a name. So now, agarviyaha, it is there in the year only. Agarviyaha. Okay, adantana madhye agarviyaha santi aglopinaha. Just a note, but we don't have to have this as a category because this agarviyaha is going to be seen. Therefore, there is no separate category like this. Adantana madhye. So what I will do, this is not required. It's just adantana madhye. I will remove this. Adantana madhye agarviyaha. Just a name only. All these this agarviyaha 11 and instead adantana 9 10 is missing. So I will make this as a 10 because, or if we keep it as 9, 9 is nothing is that to x because among the adanta there are madhye adantana madhye agarviyaha dhatavaha santi. That's it. So now 10th will be, this is our category. 10th dhatu is tatra va nijanta is the only one dhatu which is garu dhatu va nijantaha adantaha agarviyaha, and that will be atmanepadi we know, which is only one dhatu. Dhatu is garv dhatu. Garva. Garva meaning is mane.
What will be the Rupam? Va Nijanta, Gar will become Garvaya Garvaya. And here become. or Garva. So therefore, Garvayati or Garvayate, right? No. Agarviyaha Atmane Padinaha. Yes. When it is Nich is optional, then we have Garvati. Understand? Yes. Only one. Only one dhatu is there. Therefore, other two we can remove. Next category will be 11. 11 is there. Yes. Nitya Nijantaha. Those dhatus which you said no, 8 dhatus. They are Agarviyaha, Adantaha, Nitya Nijantaha. Nich Pratyaya is mandated. Only for Garv dhatu among the Agarviya it is Vikalpa. For others it is mandated. Now those dhatus. Pada, dhatu, pada, gatau. Please tell what is the form. Nich is mandated. Becomes Padaya. pada. So here only we have katha. Pa, there only. Oh, okay. Here we have to. It's not padaya. It is padaya. Padayate. Atmanepadi. Here what happens? Pada plus nich. Adhatuka pratyaya follows the adanta. That A will go away. When any angakarya for before should happen, then A will be sthanivat. Therefore, that A will, which has gone, as though it is present, prevent angakarya further happening. Therefore, nich will not cause pada dirgha. Therefore, pad plus nich will be padi, and shap will become padaya, padayate. That is what sthanivat bhavaha analvido. About that, we will discuss in the next class. So here you can see it elaborated. Where is that? Stanivatadesha. Please see. I thought of doing it, but we don't have time. This Stanivat Adesha. The topic is Stanivat Adesha. This we have to discuss for Adanta Dhatus. Okay. For Adanta Dhatus, we have to discuss this. We will discuss this maybe at the end after covering all the different types of dhatus, so that this we covered and you understand. Now, as of now, we understand that akara which has become lopa, it is as though present, preventing further angakaryam happening. That is because of sthanivat adeshaha analvido by this sutra, not this sutra. This is the sutra we have to know to understand the other sutra which is applied here. That is Achaf parasmin purvavidau. That is the sutra which is applicable here. To understand that sutra, we have to know this sutra. Okay. So Achaf parasmin purvavidau. That we will see. First, let us complete this and then we will see. Here you can see kata plus nich. Ato padayaha vriddhi will not apply. Kata plus because of stanivat adeshaha nalvidau. So therefore kata. Kat plus nich kati only. Not kati. Same thing here also. Not pada. Padayate. Okay. After completing, we will see. Right? Fine. We'll stop here. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. That akara not becoming dirgha, just take it for granted now. After covering all, we will see that. Okay. Yes. Dhanyavadaha.